ತೋಕನಲ್ಲವೇ ನಾನು ಆಗಳು ಕರುವನು ಸ್ವೀಕರಿಸುವ ಪರಿ ಆಗಳು ಕರುವನು ಸ್ವೀಕರಿಸುವ ಪರಿ ನೀ ಕರುಣಲಿಗಾರ್ ಹಾಗೆ ನಮ್ಮ ಮನೆಗೆ ನೀ ಕರುಣಲಿಗಾರ್ ಹಾಗೆ ನಮ್ಮ ಮನೆಗೆ ಬಾರಿ ಭಾಗ್ಯದ ನಿಧಿಗೆ ಬಾರಿ ಭಾಗ್ಯದ ನಿಧಿಗೆ
तुम्ही पुरे जेन्ना रिपीट करता म्हळ्यार म्हाका ह्याची वॉयस चड पूण आसा सैक्यानी योरे योरे वेंकटेशा नाव तुगे श्रीनिवासा
ದಯ ಮಾಡಿಸು ಮಹನೀಯ ಬಂದೆಯ ಗುರುರಾಯ ದಯ ಮಾಡಿಸು ಮಹನೀಯ ಬಂದೆಯ ಗುರುರಾಯ
ರೋಮ ರೋಮಗೆ ಕೋಟಿ ಲಿಂಗ ಉದುರಿಸಿದ ರೋಮ ರೋಮಕ್ಕೆ ಕೋಟಿ ರೋಮ ರೋಮಕ್ಕೆ ಕೋಟಿ ಲಿಂಗ ಉದುರಿಸಿದ ಭೀಮನ ನೆನೆದರೆ ಬಿಟ್ಟು ಹೋಗದೆ ಪಾಪ ಭೀಮನ ನೆನೆದರೆ ಬಿಟ್ಟು ಹೋಗದೆ ಪಾಪ ಸಂಜೀವರಾಯರ ಸ್ಮರಣೆ ಮಾಡಿದ ಮೇಲೆ ಸಂಜೀವರಾಯರ ಸ್ಮರಣೆ ಮಾಡಿದ ಮೇಲೆ ಅಂಜಿಕೆ ಜ್ಞಾನ ಕೈಯ ಸಜ್ಜನರಿಗೆ ಭಯವು ಕೈಯ ಅಂಜಿಕೆ ಜ್ಞಾನ ಕೈಯ ಸಜ್ಜನರಿಗೆ ಭಯವು ಕೈಯ ಪುರಂದರ ವಿಠಲನ ಪೂಜೆಯ ಮಾಡ್ಪ ಪುರಂದರ ವಿಠಲ ಪೂಜೆಯ ಮಾಡ್ಪ ಪುರಂದರ ವಿಠಲನ ಪೂಜೆಯ ಮಾಡ್ಪ ಗುರು ಮಧ್ವರಾಯರ ಸ್ಮರಣೆ ಮಾಡಿದ ಮೇಲೆ ಗುರು ಮಧ್ವರಾಯರ ಸ್ಮರಣೆ ಮಾಡಿದ ಮೇಲೆ ಸಂಜೀವರಾಯರ ಸ್ಮರಣೆ ಮಾಡಿದ ಮೇಲೆ ಸಂಜೀವರಾಯರ ಸ್ಮರಣೆ ಮಾಡಿದ ಮೇಲೆ ಅಂಜಿಕೆ ಜ್ಞಾನ ಕೈಯ ಸಜ್ಜನರಿಗೆ ಭಯವು ಕೈಯ ಅಂಜಿಕೆ ಜ್ಞಾನ ಕೈಯ ಸಜ್ಜನರಿಗೆ ಭಯವು ಕೈಯ ಭಯವು ಕೈಯ ಭಯವು ಕೈಯ
ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ಗೆಜೆಯ ಕಟ್ಟಿದವ ಗೆಜೆಯ ಕಟ್ಟಿದವ ಸುರರದೆ ಮೆಟ್ಟಿದವ ಗೆಜೆಯ ಕಟ್ಟಿದವ ಖಳರದೆ ಮೆಟ್ಟಿದವ ಗಾಯನ ಮಾಡಿದವ ಹರಿಮೂರ್ತಿ ನೋಡಿದವ ಗಾಯನ ಮಾಡಿದವ ಹರಿಮೂರ್ತಿ ನೋಡಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ತಾಳವ ತಟ್ಟಿದವ ಸುರರೊಳು ಸೇರಿದವ ತಾಳವ ತಟ್ಟಿದವ ಸುರರೊಳು ಸೇರಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ವಿಠಲನ ನೋಡಿದವ ವಿಠಲನ ನೋಡಿದವ ವೈಕುಂಠಕ್ಕೆ ಓಡಿದವ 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 ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ತಾಳವ ತಟ್ಟಿದವ ತಾಳವ ತಟ್ಟಿದವ ಸುರರೊಳು ಸೇರಿದವ ತಾಳವ ತಟ್ಟಿದವ ಸುರರೊಳು ಸೇರಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ತಂಬೂರಿ ಮೀಟಿದವ ಭವಾದಿ ದಾಟಿದವ ಭವಾದಿ ದಾಟಿದವ ಭವಾದಿ ದಾಟಿದವ
हरि ओम श्रीमद्वेदपदैरुदीरितगुण श्रीदेवदेवोत्तम श्रीमद्भक्तजनप्रिय प्रभुवरैराराधिता श्रीपते ऋग्वेद प्रिय मंत्रवर्णकरितं ऋग्वेदं संस्तुतं नानारूप समन्विते सुरगणैस्तव वेदमाराधय देवदेवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक ऋग्वेद प्रिय ऋग्वेद सेवामवधारय हरि ओम अग्निमीळे पुरोहित यज्ञस्य देवमृतबीजम् होतारं रत्नधातमम् अग्निपूर्वेभिर्रजिभिरेभ्यो नोदनैरुता स देवामेह वक्ष्यति अग्निना रयिमष्टवदभोजमेव दिवे दिवे यजतो वीरवत्तमम् अग्नेयं यज्ञमध्वरं विश्वतः परिपूरति स हि देवेषु गच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रश्रावस्तमः देवो देवेभिरागमत यदङ्गदातुषे त्वमग्ने भद्रं करिष्यसि तवेतत्सत्यमङ्गिरः उपत्वाग्रे दिवे दिवे दोषावस्तधिया वयम् नमो भरन्तयेमसि ओम यज्ञोत्पादि सर्वकामितफल श्रीदेवदेवोत्तम यज्ञाराधित यज्ञवृन्द विभव श्रीयज्ञयज्ञेश्वर ब्रह्मेन्द्रादि विशेष संस्कृत यजुर्वेद प्रिय प्रस्तुतम् छन्दोभिर्मुनिविप्रसिद्धपदं तं वेदमाराधय श्रीदेवदेवोत्तम देवतासार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक यजुर्वेद प्रिय यजुर्वेद सेवाम् अवधारय हरि ओम यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः ओम यज्ञेन यज्ञेन यज्ञमयजन्ता यजन्त यज्ञेन यज्ञमयजन्ता यज्ञमयजन्त देवा अयजन्त यज्ञमयजन्त देवाः अयजन्त देवा अयजन्त देवा तानि तानि देवा अयजन्त देवा तानि देवास्तानि तानि देवा देवास्तानि धर्माणि तानि देवा देवास्तानि धर्माणि तानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि तानि धर्माणि प्रथमानि
धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमान्यासन्नासन् प्रथमानि धर्माणि धर्माणि प्रथमान्यासन् प्रथमान्यासन्नासन् प्रथमानि प्रथमान्यासन् आसन्नित्यासन् तेह हते तेह नाकं नाकं हते तेह नाकं हनाकं नाकं अहनाकं महिमानो महिमानो नाकं अहनाकं महिमानाः नाकं महिमानो महिमानो नाकं नाकं महिमानः सजन्ते सजन्ते महिमानो नाकं नाकं महिमानः सजन्ते महिमानः सजन्ते सजन्ते महिमानो महिमानः सजन्त यत्र यत्र सजन्ते महिमानो महिमानः सजन्त यत्र सजन्त यत्र यत्र सजन्ते सजन्त यत्र पूर्वे पूर्वे यत्र सजन्ते सजन्त यत्र पूर्वे यत्र पूर्वे पूर्वे यत्र यत्र पूर्वे साध्याः साध्याः पूर्वे यत्र यत्र पूर्वे साध्याः पूर्वे साध्याः साध्याः पूर्वे पूर्वे साध्याः सन्ति सन्ति साध्याः पूर्वे पूर्वे साध्याः सन्ति साध्याः सन्ति सन्ति साध्याः साध्याः सन्ति देवा देवा सन्ति साध्याः साध्याः सन्ति देवाः सन्ति देवा देवा सन्ति सन्ति देवाः देवा इति देवाः ॐ सामोद्गीत समस्त नाम विभव श्रीदेव देवोत्तम सामाराधित सामसन्नुत पद श्रीकाम काम प्रद देवाराधित मंत्र तंत्र हितं सामोद वेद प्रिय सम्यग् ग्राहित ग्रात देवमखरितं तं वेदमाराधय श्रीदेव देवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक सामवेद प्रिय सामवेद सेवा अवधारय ओम हरि ओम एतत् सामगायन्नास्ते हाउ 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 अहमन्नम् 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 अहमन्नादो अहमन्नादो अहमन्नादः अहग्गश्लोककृत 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 अहमस्मिन् प्रथमजातस्याः पूर्वं देवेभ्यो अमृतस्य नाभाहि अहमेव भुवनमभ्यभवान् सुवर्णज्योतिः एवं वेद इत्युपनिषत् ओम् ओम गीर्वाणस्तुतपादपङ्कजसुरात् प्राणप्रदार्थर्वणम् कर्माराधित कर्मशान्तिकरः श्रीदेव देवोत्तम सर्वार्थप्रिय सर्ववन्दितपदार्थ सर्वप्रिय श्रीकरम् सर्वाभीष्टसुखप्रदम् हितकरम् वेदमाराधय श्रीदेव देवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक अथर्ववेद प्रिय अथर्ववेद सेवामवधारय हरि ओम अतो देवावन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे यतो व्रतानि पशपशे इन्द्रस्य युज्यस्सका तद्विष्णो परमं पदं सदा पश्यन्ति सूरयाः दिवेव चक्षुरादम् तद्विप्रातो विपन्यवो जाग्रवां स्वसमिन्धते विष्णोर्यत् परमं पदम् ॐ
वेदैरपि वेदितव्यवचने वेदान्तविद्याधर ब्रह्माण्डैरमितैरगुणैरवहित श्रीदेवदेवोत्तम ज्ञानानंद सुख प्रदय कलय वेदांत शास्त्र प्रिय भक्ताभीष्टदं भुक्तिमुक्तिपदं वेदान्तमाश्रावय श्रीदेवदेवोत्तम देवदास सार्वभौम अखिलांड कोटि ब्रह्मांड नायक वेदांत शास्त्र प्रिय वेदांत शास्त्र सेवामवधारय। हरि ओम। नारायणं गुणैः सर्वैरुदीर्णं देववर्जितं ज्ञेयं गम्यं गुरुश्चापि नत्वा सूत्रार्थ उच्यते। नमो नमो जय दोषदूर पूर्णगुणात्मने विरिञ्च सर्वपूर्वेश वन्द्याय शिवरायते संभाषण। हरि ओम। मध्वमते जगत्कारणं किं विष्णुः स एव परब्रह्म सविष्णुरिति कथं ज्ञातव्यं शास्त्रात् कानि शास्त्राणि प्रमाणानि सर्वे वेदाः भारतं पञ्चरात्रं मूलरामायणम् एतानि शास्त्राणि तेषाम् अनुकूलानि इतरशाकानि च प्रमाणानि न इतराणि। अन्यशास्त्राणि केन रचितानि कस्मात् तान्य प्रमाणानि अयोग्यजीवानां मोहनार्थं विष्णोराज्ञया तानि शास्त्राणि परमात्मनः किं प्रयोजनं नास्ति। लोके आनन्दोगवतः पुरुषस्य नृत्यगानादिवत प्रयोजनान् अपेक्षैव सृष्टिः। जीवाः परमात्मनः अत्यन्त भिन्नाः वा जीवाः परमात्मनः अत्यन्त भिन्नाः। जीवस्य स्वरूपं कीदृशं त्रिविधं मुक्तियोग्यानां ज्ञानानन्दस्वरूपं तमोयोग्यानाम् अज्ञान दुःखस्वरूपं नित्यसंसारिणां मिश्रस्वरूपं। जीवाः भगवदीना वा स्वतन्त्रा वा परमात्मादीनाः एव तथापि तेषां किञ्चित् भगवद्दत्र स्वातन्त्र्यमस्ति। तथा न चेत् शास्त्रस्य निष्प्रयोजनं त्वं स्यात् खलु। जीवानां भूतसम्बन्धो देहान्ते निवर्तते वा न वा न निवर्तन्ते। जीवाः कर्मानुसारेण भूयो भूयो जन्मान्तरं प्राप्नुवन्ति। जीवानां जन्मान्तरादिक्लेशात् कथं मुक्तिः परमात्मानुग्रहजन्य तदपरोक्षेण मोक्षः संभवति। परमात्मानुग्रह कथं संभवति श्रवणमननादिभिः हरिगुरुभक्तिः शमदमनाभिः संभवति। कर्मणः प्रयोजनं नास्ति किम् अस्ति। कर्म द्विविधं काम्यम् अकाम्यमिति। काम्यकर्म ऐहिकफलं ददाति। अकर्म्याकर्म अपरोक्षात् पूर्वभावी चेत् ज्ञानसाधनं भवति। उत्तरभावी चेत् मोक्षे आनन्दातिशयं ददाति। मोक्षः कीदृशः भूतबन्ध निवृत्तिरेव मोक्षः। हरिः ओम्। पूर्वेषां कथया पुराणमिते जानन्ते जातं सदा भक्त्या भागवतादिभाग्यमेदं श्रीदेवदेवोत्तम लक्ष्मीनाथदवाङ्गदर्शनकरं गोपालचूडामणे दिव्यध्यानपुराणपूर्णपुरुषे राख्यातमाकर्णय श्रीदेवदेवोत्तम देवता सर्व अखिलाण्डकोटि ब्रह्माण्डनायक पुराणप्रिय पुराणसेवामवधारय। हरि ओम। जन्माद्यस्य तोन्मयादृतश्चार्तेष्वभिज्ञस्वराट्
तेने ब्रह्मरथाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना तेव सदा निरस्तकोकं सत्यं परं धीमहि ओम नमो देव्यै महादेव्यै शिवाय सहतन्नमः नमः प्रकृते भद्राय नेता प्रणता कृतां रौद्राय नमो नित्याय नमो नमः ज्योत्साय चेन्द्ररूपिण्यै सुखाय सहतन्नमः कल्याणे प्रणतां वृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्ये भूभृतां लक्ष्मी शर्वाण्ये नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिण्यै ख्याते तथैव कृष्णाय धूम्राय सहतन्नमः अतिसौम्यातिरौद्राय नतातस्यै नमो नमः नमो जगत्प्रतिष्ठाय देव्यै कृत्यै नमो नमः ओम या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मात्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्रे भूतानां चाकलेशिया भूतेषु तस्यै व्याप्ते देवी नमो नमः चितिरूपेण या कृष्णमेतद्व्यापिस्थिता विगत नमस्तस्यै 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 नमो नमः अयोध्यापुरनेतारं मिथिलापुरनायकां राघवाणामलङ्कारं वैदेयामलङ्ग्र्यां रघूणां कुलदीपञ्च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीरवरेक्षणं चन्द्रकान्तान्नां भोजं चन्द्रबिम्बोपमानं मत्तमातङ्गममनं मत्तहंसवधूगतां चन्द्रानादभुजामयं ध्यं कुङ्कुमार्द्रकुचस्थलं चापालङ्कृताहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तानं प्रणिपात्रप्रसादिकां कालमेघनिदं रामं कार्तस्वरमप्रभं दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणं कटाभ्याभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृढशाकारौ त्रिलोक्यग्रहदम्पती इमौ युवां प्रणम्यहं भजाम्यद्य कृतार्थताम् अनेन स्तौर्यस्तुत्यं रामं सीतां च भक्तितः
तस्य दौतनुतां पुण्या सपदं सकलार्थतः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् ओम वेदा वेद्य निगद्य वृंदवदित श्रीगद्य पद्य प्रिय संपाद्य प्रतिपादितार्ति निजय श्रीदेव देवोत्तम विद्यार्थे रमितेक्षरे निगदिगतं वेद्यं सुविद्यार्वनिते गद्यं पद्य इहत्यवादृतात् वलसत् गद्य प्रिय श्रीपते श्रीदेव देवोत्तम देवदात् सार्वभौम अखिलाण्ड कोटि ब्रह्मांड नायक गद्य प्रिय गद्य सेवामवधारय हरे ओम आदिकेशव दामोदर माधवेत्यनंत नामधेतायुत परब्रह्मन् चतुर्मुख पूज्य इक्ष्वासु हरिश्चंद्र सगर दिलीप मनो दशरथ महाराज रामावतार विभीषण सेव्यमान उभय कावेरी सहस्र प्रणादि शेष शायन् भूर्लक्ष्मी समेत वैकुंठ श्रीरंगनाथ परवासुदेव प्रणवाकार विमानरज्ञ दुस्सामाथर्वाणि चतुर्वेद शृंग सप्त प्राकार गोपुर मार्ग सेवित चित्रमंडप महामंडप गरुड़ स्तंभ नित्योत्सव पक्षोत्सव मासोत्सव संवरोत्सव संवत्सरोत्सव रथोत्सव महावैभव अतल वितल सुतल तलातल रसातल पाताल महापातालस्योपरि भूर्लोक भुवर्लोक स्वर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकादि चतुर्दश भुवनाधीश चंद्र पुष्करिणी पुन्नाग तरुतल निलय वज्रवैडूर गोमेधकादि सहस्र मंडप विलास उत्तंग मेघमंडल कुंडाकर रमणीय नाना प्रदीप लीला विनोद विचित्र नृत्य वाद्य नाट्य देव दुंदुभि सकल लक्षण संयुत भूसुर परिवेष्टित जन जनको जन जगन्मोहक वीर पुरुष जगदेकनाथ नित्यानंद निरंजनाभ नीलमेघ श्याम कोमलांग राजीव नेत्र मुखे चंद्रहास्य नखे चंद्रभाष्य दिगंतराज्य वैद्य वीणादि साम्राज्य श्रीरंगनायक भजेहम भजामि ओम इंद्रादष्टकलोकपाल विजय श्रीदेव देवोत्तम भक्त्याभीप्सित कष्टनाशन सुर पुष्टिप्रद श्रीपदे इष्टानंदमदष्टकं प्रियकरं संकष्ट निर्मूलनं संतुष्टार्थमुदावृतार्थष्टकमिदं तत्सेव्यमाराधय श्रीदेव देवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक अष्टक प्रिय अष्टक सेवाम अवधारय श्रीराम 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 श्रीरामचन्द्र कृपालु भज मन हरण भव भयदारुणं नवकञ्ज लोचन कञ्ज मुख करकञ्ज पदकञ्जारुणं श्रीराम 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 कन्दर्प अगणित अमित छवि नवनील नीरद सुन्दरं पटुपीतमानहु तडितरुचियुत नौमि जनकसुतावरं श्रीराम चन्द्रकृपाळु भज मन हरण भव भयदारुणं श्रीराम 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 श्रीराम
श्रीरङ्गप्रियरङ्गदङ्गमुनिभिः कैश्चित् प्रधानोदितम् सङ्गीतप्रियसप्तसप्तगीतैः सद्दीर्घरस्वस्वरैः आख्यातं जगतामभीतसुखदं सङ्गीतमाकर्णय देवदेवोत्तम देवदास सार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक संगीतप्रिय संगीतसेवामवधारय जय विद्याधिराजतनया जय विद्याधीशयतिवरा जय विद्याधिराजतनया जय विद्याधीशयतिवरा जय मध्वयति कुलशेखरा जय मध्वयति कुलशेखरा जय गौड सारस्वत
ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಗಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಗಳು. ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಗಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಗಳು. ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ. ಕೋಟಿ ಕೋಟಿ ಭೃತ್ಯರಿರಲು ಹಾಟ ಕಾಂಬರನ ಸೇವೆ. ಕೋಟಿ ಕೋಟಿ ಭೃತ್ಯರಿರಲು ಹಾಟ ಕಾಂಬರನ ಸೇವೆ. ಸಾಟಿ ಇಲ್ಲದೆ ಮಾಡಿ ಪೂರ್ಣ ನೋಟದಿಂದ ಸುಖಿಸುತ್ತಿಹಳು. ಸಾಟಿ ಇಲ್ಲದೆ ಮಾಡಿ ನೋಟದಿಂದ ಸುಖಿಸುತ್ತಿಹಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ. ಛತ್ರ ಚಾಮರ ವ್ಯಜನ ಪರ್ಯಂಕ ಪಾತ್ರ ರೂಪದಲ್ಲಿ ನಿಂತು. ಛತ್ರ ಚಾಮರ ವ್ಯಜನ ಪರ್ಯಂಕ ಪಾತ್ರ ರೂಪದಲ್ಲಿ ನಿಂತು. ಚಿತ್ರ ಚರಿತ ನಾದ ಹರಿಯ ನಿತ್ಯ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ನಿತ್ಯ ಚರಿತ ನಾದ ಹರಿಯ ನಿತ್ಯ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ. ಸರ್ವತ್ರ ದಿವ್ಯಾಪ್ತನಾದ ಸರ್ವಲೋಕರಹಿತನಾದ. ಸರ್ವತ್ರ ದಿವ್ಯಾಪ್ತನಾದ ಸರ್ವಲೋಕರಹಿತನಾದ. ಸರ್ವಾದಿವನ್ಯ ಪುರಂದರ ವಿಠಲನ ಸರ್ವಕಾಲ ಸೇವಿಸುವಳು. ಸರ್ವಾದಿವನ್ಯ ಪುರಂದರ ವಿಠಲನ ಸರ್ವಕಾಲ ಸೇವಿಸುವಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಸಾನುರಾಗದಿಂದ ಹರಿಯ ಪಾದ ಸೇವೆ ಮಾಡುತ್ತಿಹಳು. ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿ, ಏನು ಧನ್ಯಳೋ ಲಘುವಿಯಂಥ ಮಾನ್ಯಳೋ. पूर्णं भद्रमति प्रसन्नमुदेर्वृत्ततो गच्छति. सन्माङ्गल्यकरं परं गुणनिधे गोपालकृष्णप्रभो. शङ्खध्वानमिदं सदा शृणु हरे श्रीदेवदेवोत्तम. श्रीदेवदेवोत्तम देवतासार्वभौम अखिलाण्डकोटि ब्रह्माण्डनायक. शङ्खवाद्यप्रिय शङ्खवाद्यसेवाम् अवधारय. लक्ष्मी वल्लभ वेणुवादन परम सप्तस्वरालंकृतम तालाष्टवाद्यघोषसहितं श्रीदेव देवोत्तम गंधर्वाप्सरयो सेवितपदं ब्रह्मादिवन्द्याच्युतं श्रीमन्विश्वपुरादिवास भगवन्तं वेदनादं शृणु श्रीदेव देवोत्तम देवता
नाट्यं वाचकमङ्गमिन्द्रदा रामादियुक्तं यत् तल्लास्यं पुनरत्ताण्डवमिति द्विधा विभक्तं पुरा लोके साम्प्रतमेव देवभूता विपस्समुज्जम्बितं नृत्यं मानसमोदभोजनकं मामालोक्यताम् श्रीदेवदेवोत्तम देवतात् सार्वभौम अखिलाण्ड कोटि ब्रह्माण्ड नायक नाट्यप्रिय नृत्यसेवाम् अवधारय। शङ्करि पाहि मां श्रीराजराजेश्वरी कृपाकरि शङ्करि पाहि मां श्रीराजराजेश्वरी कृपाकरि शङ्करि पाहि मां श्रीराजराजेश्वरी श्रीराजराजेश्वरी कृपाकरि शङ्करि पाहि मां श्रीराजराजेश्वरी। Sari gama pa, sari gama pa, da pa ma pa da pa ni sa sari sari gama ri sa sa da pa ma ri sari gama pa hi mam Shri Rajarajeshwari Kripakari Shankari pahi mam Shri Rajarajeshwari. भंजनी जनरंजनी निरंजनी भंड चंड मुंड खंडनी महिष भंजनी जनरंजनी निरंजनी पंडित श्री गुहदास पोषिणी सुभाषिणी रिपुभीषणी वरभूषणी पंडित
ని సరి గమ ప సారి గమ పాద పమ పద పని స పని సరి సరి గమ రి స సద పమ రి సరి గమ పాహి మాం శ్రీ రాజరాజేశ్వరి కృపాకరి శంకరి పాహి మాం శ్రీ రాజరాజేశ్వరి गोविन्दाच्युत माधवाखिलपदे गोवर्धनोद्धारक मायामोहितमूर्जित प्रेमिदं श्रीराजराजेश्वर शत्रुध्वंसनपायशरणं प्राप्तं वसन्तं सदा कामं कामय कामितार्थफलदं श्रीकान्तं सन्तोषय श्रीदेवदेवोत्तम देवतासार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक मौर्यवाद्यप्रिय मौर्यवाद्यसेवाम् अवधारय
पंचवाद्यं प्रभो बेरी भेद समन्विते विजय संतोषमत्संसदं शंकादि प्रिय वेणुनाद विजना वीणाद वाद्य प्रिय वाद्यं सद्य हेवादारे हरे श्रीदेव देवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक सर्ववाद्य प्रिय सर्ववाद्य सेवामवदारय पूर्वे साध्या सन्ति देवाः ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपतमायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति
य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति प्रत्येव तिष्ठति प्रत्येव तिष्ठति स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतपर्जन्या पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अदनाः सदनाः सन्तु जीवन्तु शरदः शतं सर्वे च सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु आ कश्चित् दुःखभाग् भवेत् कुलदेव चरणारविन्दात् गोविन्द
ಹೇಳ್ಬೇಡಿ. ನಿಮ್ಮ ಶೋಲ್ಡರ್ ಮೇಲೆ ಕ್ಯಾಮರಾ ಇಟ್ಕೊಂಡಿದ್ದೀನಿ. ಕೂತ್ಕೊಳ್ತೀನಿ. श्री श्री विद्याधीश तीर्थ स्वामी महाराज की आयचे हे संध्याकाळी अत्यंत सुंदर जावनो देवालय अभंग प्रस्तुत करून आमकां सर्वांक एक दैविक अनुभव दिवचो आसले. श्रीमती कविता शेणे मंगळूर आणि तांगेले साथी जावन आशिल्ले आसले. हार्मोनियमांतू वैभव प्रभू किन्निगोळी, तबलांतू अश्वथ शेणे कटपाडी, ताळांतू श्रीशा शेणे उडुपी हांग सर्वांक देवळाचे कमिटी तर्फेन तशीच दिनेश पै आणि दिव्या पै दंपती तर्फेन धन्यवाद अर्पण करता. हांका स्थानीय देव श्री शांतेरी कामाक्षी रामनाथ बेताळ सहित सर्व देवालय अनुग्रह आणि विशेष जावन आमगेले गुरुवर्याले संपूर्ण आशीर्वाद प्राप्ती जावो म्हणून देवाचरणी प्रार्थना करता. धन्यवाद. तशीच फाल्या दिसू चंपाषष्ठी तशें जावन तिरुमल देवस्थानांतू उत्सव आसा. चंपाषष्ठीचे वर्षांप्रती जावचे वर्सासनाचे कार्यक्रम तशें जावन समाज बांधवान पुरा लोकांची जेवणाक फाल्याक तिरुमल देवस्थाना येवका म्हणून विनंती करता. हांगा ही जेवण आसा. हांगा सेवेदारांक आनी कोण कोण भिक्षा केल्या त्यान पुरा लोकांक हांगा घेवचे आनी गांवसांग उरचे वचून फाल्याक पुरा लोकांक तिरुमल देवस्थाना जेवणा येवका. व्हॉलंटियर्स आनी पुरा लोकांनी चिवाडच्याक तिरुमल देवस्थाना येवका म्हणून विनंती करता. तशीच राम नाम जप फाल्याक तिरुमलांतू 1 घंटेच्यान 1:30 वरे 11 to 1:30 1 घंटेच्यान 1.5 घंटे पासून राम नाम जप तिरुमल देवस्थानात उरता. ताजे नंतर भोजनाची व्यवस्था आसा. तशें फाल्याक पुरा लोकांच्या डावात लोकांक तिरुमल देवस्थाना येवका म्हणून विनंती करता. तशीच गुरुवर्यालय कॅम्प हांगा जाताना आमगेले समितीन तीर्मान मनान तशी संकल्प केला कसा की म्हळ्यार आमगेले परमपूजनीय गुरुवर्यान दिल सेंटर जानकीपती म्हळ्यार कामाक्षी देवस्थानात सेंटर हांगा 2 कोटी राम नाम जप संपन्न करून गुरुवर्याक आमी खुशेन रिपोर्ट करता की आमगेले 2 कोटी जाल्ले म्हणून सांगता अशी मना संकल्प केल्ले. फाल्या दिसाक आमगेल्या गांवच्या पुरा लोकांनी सहकार केल्लो म्हणून तर जाल्यार सकाळी जो 6 ते 7 घंटे 1 तासा भितर कनिष्ठ 200 लोकांक तर आयल म्हणून तर जाल्यार त्या फाल्याकाची 2 कोटी खर्चाक जाता म्हणून सांगच्याक खुश जाता. म्हळ्यार खाली 1.5 लाख जप शॉर्टेज आसा. 2 कोटी जावच्याक 1.5 लाख जप कमी जाता. तशें जावन जापकांनी 200 लोकांक किंवा चड लोकांक फाल्याक 6 येवन हे 2 कोटी कंप्लीट करून आमी गुरुवर्याक चरणाक हे रिपोर्ट करच्याक तुम्ही पुरा लोकांनी सहकार करता म्हणून अनेक पण तुमगेले विनंती करता. तशीच फाल्याक कामाक्षी देव पालकी पेंटा वता. तिरुमल देव प्राकारान सुद्धा वता. तशें जावन थोड्या व्हॉलंटियर्सांना कामाक्षी देवा सांगाती पेंटावाची पालखी सेवेत व्हॉलंटियर्सान सहकार दिवचो. तशी थोड्या लोकांना तिरुमल देवस्थान येवन देव प्राकारात पालखीत तू येता थंय बी तुम्ही सहकार दिवका म्हणून विनंती करता. दोन्ही देवा 6:30 घंट्याक भायर पडताची कित्याक की म्हळ्यार जेवण 8 घंट्याक 8:30 घंट्याक आमगेल कोंकणी मूरू मुत्तू कलावृंदा रूपकला तंडा कुंदापुरा हांगेले नाटक चलता. तशें जावन हे नाटकाक 8:30 येवका जावचे खातीर 8 घंट्याक जेवणा व्यवस्था केल्लो आसा. हे पुरा लोकांनी सहकार दिवका म्हणून विनंती करता. गुरुवार्यान गुरुवार दिवस मुकामा वच्चे थंय पसून जल्तीतले चड लोकांना जापकान सहकार दिवका. नाटक फाल्यां जावचे थंय आमगेले इतले दीस जो कार्यक्रम जाला रामनाथ सभागृह सांस्कृतिक कार्यक्रम जाल्ले सभागृह रामनाथ सभागृह येवका म्हणून विनंती करता. आनी भिक्षी करता लोकांक संडे ट्यूसडे थर्सडे म्हळ्यार आयतारा मंगळारा गुरुवारा मात्र अवकाश आसा. बुधवारा एकादशी जावच्या वचून दिवली दवरताची. तशें जावन बुधवार दिवस भिक्षेचे कार्यक्रम उरना. तशें जावन आयतारा मंगळारा गुरुवारा कोण कोण गुरुवार्याले भिक्षे सेवे भाग घेवचे आसात तांणी पुरा भिक्षे सेवे भाग घेवका. तशीच एकादशी दिवस एके भजनेक तिरुमल देवस्थानात वरिकाची येवन तुम्ही सहकार दिवका म्हणून विनंती करता. श्री श्री संस्थान गोकर्ण प्रदगाळी जीवत मठाधीश परमपूजनीय श्री विद्याधीश तीर्थ स्वामी गुरु महाराज की.
चलतदी